सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। दशकं 61। ततश्च बृन्दावनतोऽतिदूरतो वनं गतस्त्वं खलु गोपगोकुलैः हृदन्तरे भक्ततरद्विजाङ्गना कदम्बकानुग्रहणाग्रहं वहन् ततो निरीक्ष्या शरणे वनान्तरे किशोरलोकं क्षुदितं तृषाकुलम् अदूरतो यज्ञपरान् द्विजान् प्रति व्यसर्जयोदीदिवियाचनाय तान् गतेष्वतो तेष्वभिधाय तेऽभिधां कुमारकेष्वोदनयाचिषु प्रभो श्रुतिस्थिर अप्यभिनिन्युरश्रुतिं न किञ्चिदूचुश्च महीसुरोत्तमाः अनादरात् खिन्नधियो हि बालकाः समाययोर्युक्तमिदं ह्ययज्वसो चिरादभक्ता खलु ते महीसुराः कथं हि भक्तं त्वयि ते समर्प्यते निवेदयध्वं गृहिणी जनाय मां दिशेयुरन्नं करुणाकुलायिमाः इति स्मितार्द्रं भवतेरितागताः ते दारकादारजनं ययाचिरे गृहीतनाम्ने त्वयि सम्भ्रमाकुलाः चतुर्विधं भोज्यरसं प्रगृह्यताः चिरं धृतत्वत्प्रविलोकनाग्रहाः स्वकैर्निरुद्धा अपि तूर्णमाययुः विलोलपिञ्चं चिकुरे कपोलयोः समुल्लसत्कुण्डलम् आर्द्रमीक्षिते निधाय बाहुं सुहृदं ससीमने स्थितं भवन्तं समलोकयन्तताः तदा च काचित् वधुपागमोद्यता गृहीतहस्ता दयितेन यज्वना तदैव सञ्चिन्त्य भवन्तमञ्जसा विवेश कैवल्यम् अहो कृतिन्यसौ आदाय भोज्याननुगृह्यता पुनः त्वदङ्गसङ्गस्पृहयोर्जतीर्गृहं विलोक्य यज्ञाय विसर्जयन्निमाः चकर्तभर्तॄनपि ता स्वगर्हणान् निरूप्य दोषं निजमङ्गनाजने विलोक्य भक्तिं च पुनर्विचारिभिः प्रबुद्धतत्त्वैस्त्वमभिष्टुतो द्विजैः मरुत्पुराधीश निरुन्धि मे गदान्। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।